अधुना वयं समारोपकार्यक्रमस्य आरम्भं कुर्मः। महाभागाः आगतवन्तः, तर्हि कार्यक्रमस्य आरम्भं कुर्मः। तर्हि समीर फड्के महोदय सूत्रसञ्चालनम् आरम्भं करोतु। अधुना आरम्भं कुर्मः। अनम्यूट भवतु महोदय, अनम्यूट भवतु प्रथम। धन्यवाद महोदय। नमस्कारः सर्वे, स्वागतम्। अद्य अस्माकं संस्कृतसम्भाषणस्य वर्गस्य अन्तिमदिनम्। अद्यतनस्य विशेषसत्रे अहं समीर फड्के भवन्तं सर्वाणां स्वागतं करोमि। तथा अस्माकं शिक्षकद्वय श्री संदीप देशमुख महोदय तथा श्रीमती रेणुका डुसे महोदया येषां कृतज्ञपूर्वकं स्वागतम्। अद्यतन विशेषसत्रस्य विशेष अतिथिगणानां च स्वागतम्। अस्य सत्रस्य केचित् दिनपूर्वे वयं सर्वे एते संस्कृतवर्गे प्रविशवन्तः। प्रवेशसमये अन्तरे बहुना कुशङ्काः आसन्। अहं वक्तुं शक्नोमि वा, पठितुं शक्नोमि वा, सम्भाषणं जानामि वा न वा इति अनेकाः शङ्काः आसन्। परन्तु 23 सेप्टेम्बरतमदिनाङ्कतः 10 दिनानि अत्यन्तशीघ्रं गतवन्तः। सम्भाषणवर्गे न केवलम् अस्माकं कुशङ्काः निराकृताः, परन्तु एषः अनुभवः अत्यन्त आह्लादकरः आसीत्। अद्यतनकार्यक्रमः अस्य वर्गस्य फलश्रुतिं वर्तते। कार्यक्रमस्य आरम्भे भारतमातुं पूजनं तथा सरस्वती वन्दनं कुर्मः। अतः भारतमाता वन्दनं सरस्वती वन्दनं च कुर्वतु इति श्रिया महोदयां विनामि। श्रिया महोदय। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रामृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। धन्यवाद श्रिया महोदय। अस्य शिबिरगीतः अपि अत्यन्त समर्पकम् आसीत्। किमर्थमिदवर्गम्? अस्य प्रश्नस्य उत्तरम् एतत् गीते सम्यक् अददत्। अतः अधुना रवीना महोदया शिबिरगीतं सादरं करिष्यति। रवीना नमस्कारं। नमस्कारं। शिबिरगीतं पठत संस्कृतं वदत संस्कृतं लसुत संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं लससि यत्र भवभयापहारि मुनिभिरार्जितं कीर्तिरार्जिता यस्य प्रणयनात् व्यासभास कालिदास वाणमुख्य कविभिः पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि स्थानमूर्जितं यस्य मन्वते वाङ्निचिन्तका हि भाक्षु यस्य वीक्षमधुरतं यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरां वसत पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृते च प्रयनाच्च मनुकुलं
जयतु संस्कृतं जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु मनुकुलं पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि। धन्यवाद। धन्यवाद रवीना महोदय। इति अत्यंत सम्यकम् आरम्भः आसीत्। सर्वे उपस्थिता महोदयाः, पूर्वे अहं प्रबन्धनशास्त्रे एका रोचका संज्ञा पठवता। एकस्य संघस्य अथवा वर्गस्य जीवनचक्रं किम् आसीत्? तो आङ्ग्लभाषायां वदते फॉर्मिंग, स्टॉर्मिंग, नॉर्मिंग एंड परफॉर्मिंग। संस्कृतभाषायां मया परिभाषिता घटनं तथा क्षुब्धनं अपत्समीकरणं च निर्वहनं। तथा एषः वर्गः केवल 10 दिने एव फॉर्मिंग तः अथवा घटनं तः परफॉर्मिंग पर्यन्तं प्रवासवान्। अतः अद्यतन कार्यक्रमे एषस्य वर्गस्य प्रतिभायाम् आविष्कारं कुर्मः। प्रथमतः एषः सम्भाषणवर्गः। अतः प्रथमतः राघव महोदयः, श्रिया महोदया च एकसंवादं सादरं कुरुतः। राघव महोदय, श्रिया महोदय। नमस्कार। स्टार्ट करें। श्रिया महोदय अनम्यूट भवतु श्रिया। नमो नमः आचार्य। नमो नमः। उपविशतु। धन्यवादः। अद्य वयं सर्वे संस्कृतविषये पठामः। आम्, अहमपि संस्कृतविषये ज्ञातुम् इच्छामि। अद्य अहं संस्कृतभाषायाः महत्त्वं वदामि। अवधानं दत्वा सम्यक् शृण्वन्तु। संस्कृतभाषा अतीव प्राचीनभाषा, देवानां भाषा इति तस्याः ख्यातिः। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति अस्माकं चतुर्वेदाः तथा उपनिषदाः, पुराणानि च संस्कृतभाषायां भूषणानि एव। संस्कृतभाषायां बहूनि सुभाषितानि सन्ति। संस्कृतभाषायाः अभ्यासेन वाणी निर्देशः भवति। सत्यं खलु? संस्कृतभाषायाः अभ्यासेन चारणम् आचरणं तथा विचारं सुन्दरं भवति। योग्यमस्ति। संस्कृतभाषा वैज्ञानिकभाषा अस्ति। अथ वयं संस्कृतभाषा न केवलं स्मरामः तथा पठामः। आम्, संस्कृतभाषा मम प्रियभाषा अस्ति। उत्तमं। तर्हि इतः परं वयं संस्कृतभाषायाः अध्ययनं कुर्मः तथा संस्कृतवर्धनार्थं प्रचारः प्रसारः च कुर्मः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। उत्तमं राघव महोदय तथा श्रिया महोदय। अधुना धनश्री आप्टे महोदय सुभाषितानि निवेदयिष्यते। धनश्री। नमस्कारं। संस्कृतभाषा सर्वासां भाषाणां जननी अस्ति। अद्य अहं किञ्चित् संस्कृतेन वक्तुं शक्नोमि। तादृशं धैर्यम् अहम् अनुभवामि। अतः अहं मम शिक्षकद्वयं तथा च संस्कृतभारती संस्थां प्रति कृतज्ञा अस्मि। सुभाषितानि सद्वर्तनञ्च विद्वत्ता च तथा अध्यापनकौशलं शिष्यप्रियतमेतदि गुरोर्गुण चतुष्टयम्। धन्यवादः। धन्यवाद धनश्री महोदय। अतः अधुना
मुग्धा देशपांडे महोदय एकं गीतं गायिष्यति। मुग्धा महोदय। आम्, नमस्कारम्। वन्दे तव पदयुगुलं देवि शारदे, वन्दे तव पदयुगुलं देवि शारदे, देहि यशकार्येऽस्मिन् भक्तकामदे, वन्दे तव पदयुगुलं देवि शारदे, धवलम् इदं वसनं ते वदनमुज्ज्वलं, रूपं तव स्वर्णमितुं नैव विधिदलम्, औहयन्ति रक्षार्थं त्वां सुराः सदा, त्वां स्तुवन्ति कवयो मुनयश्च सर्वदा, रुचिरस्वरवर्णपदे विमलबुद्धिदे, वन्दे तव पदयुगुलं देवि शारदे। धन्यवादः। धन्यवाद धन्यवाद मुग्धा महोदय। महाराष्ट्र देशस्य परम्परायां वीररसस्य प्रकटीकरणम् अर्थम् एकः विशेषः काव्यप्रकारः वर्तते। एषः काव्यप्रकारः पोवाडा। अधुना नम्रता महोदय एकः पोवाडा सादरं करोति। नम्रता महोदय। नमो नमः। नमो नमः। नमो। भारते भातु भारती संस्कृता सती विपुल गुणवती, भारते भातु भारती संस्कृता सती विपुल गुणवती, प्रतिष्ठितमस्तु रसिकहृदये अस्तु वः स्नेह कवीराय, प्रतिष्ठितमस्तु रसिकहृदये अस्तु वः स्नेह कवीराय, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी, यत्र देवी शारदा यत्र देवी शारदा सीता राधा अनुसूया, यत्र देवी शारदा सीता राधा अनुसूया, सावित्री लक्ष्मी जी, सावित्री लक्ष्मी जी, अहिल्या रानी लक्ष्मी जी, अहिल्या रानी लक्ष्मी जी, जिजाऊ ताराबाई च, जिजाऊ ताराबाई च, शक्तियुक्तं भारत भूतले जी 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 जी, शक्तियुक्तं भारत भूतले जी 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 जी, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी, भारते भातु भारती संस्कृता सती विपुल गुणवती, भारते भातु भारती संस्कृता सती विपुल गुणवती, प्रतिष्ठितमस्तु रसिकहृदये अस्तु वः स्नेह कवीराय, प्रतिष्ठितमस्तु रसिकहृदये अस्तु वः स्नेह कवीराय, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी, चिरं स्यात् येन राष्ट्रकार्ये हो जी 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 जी। धन्यवादः। अतीव सुंदरम। महोदय सवर्गे सर्वाः छात्राः मनोगतं सादरं कर्तुम् इच्छन्ति, परन्तु अल्पसमयकारणे 3 छात्राणि एव एषः कार्यक्रमे मनोगतं सादरं करिष्यन्ति। प्रथमतः श्री सुनील पटवर्धन महोदय मनोगतं वदिष्यति। श्री सुनील पटवर्धन महोदय। आम्, नमस्ते। अहमत्र संस्कृतं पठनार्थम् आगतवान्। अन्तर्जालचालित सम्भाषणवर्गं प्रति समाधानार्थम् अहं किञ्चित् आपद् अनुभूतवान्। एकवारम् अहम् ईदृश प्रशिक्षणम् उपसेवितवान्, किन्तु तत् अन्तर्जाले नासीत्। प्रारम्भे
समाधानार्थं किञ्चित् आपद् आसीत् अनन्तरं वर्गे वातावरणं सम्यक् भूतवान् अहम् इदानीं विस्खलितं संस्कृतं वक्तुं शक्नोमि इदानीं मया किञ्चित् आत्मविश्वासम् आगतम् अस्खलितं संस्कृतं वदनार्थं मया बहु प्रयासं करणीयम् अहं मन्ये अग्रे अहं पत्रद्वारा संस्कृतं करोमि धन्यवाद धन्यवादः अधुना अर्चना महोदया एकं गीतं सादरं करिष्यति अर्चना महोदया नमो नमः सैन्यमिदं सैन्यं संस्कृतसैन्यमिदं सैन्यं कार्यमहो कार्यं संस्कृतकार्यमहो कार्यं न धारयति शस्त्रं न कारयति युद्धं विनापि शस्त्रं विनैव युद्धं जयति जगत् सर्वं सैन्यमिदं सैन्यं संस्कृतसैन्यमिदं सैन्यं कार्यमहो कार्यं संस्कृतकार्यमहो कार्यं प्रतिजनपदमिति ग्रामे ग्रामे सञ्चरति ग्रामे नगरे जन जन हृदये प्रसारयति ध्येयं सैन्यमिदं सैन्यं संस्कृतसैन्यमिदं सैन्यं कार्यमहो कार्यं संस्कृतकार्यमहो कार्यं न किंचिदपि सैन्यं नहि कदापि प्रतिगमनं प्रचण्डतर विश्वासपराणां लक्ष्यमुखं गमनं सैन्यमिदं सैन्यं संस्कृतसैन्यमिदं सैन्यं कार्यमहो कार्यं संस्कृतकार्यमहो कार्यं संस्कृतमिदं नयति संस्कृतस्यन्दनपि वहति संस्कृतसंस्कृतिः सङ्गमनेन समरसतां तु नयते सैन्यमिदं सैन्यं संस्कृतसैन्यमिदं सैन्यं कार्यमहो कार्यं संस्कृतकार्यमहो कार्यं धन्यवादः धन्यवाद अर्चना महोदय धन्यवाद अधुना अग्रे गच्छामः श्रिया महोदया भक्ति महोदया च अधुना एकं गीतं प्रस्तुतं करोति भक्ति महोदया भक्ति महोदया अस्ति वा आम् अस्ति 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 वीडियो ऑन करो तो कृपया You cannot start your video because host has stopped it. वयम् नारायणी महोदय कृपया तस्य निवारणं करोतु कृपया नारायणी अस्ति वा कृतवती अस्तु करोतु भक्ति महोदय श्रेया अहो एषः भवत्याः पुत्रः सम्यक् गायति खलु सङ्गीतकक्षां गच्छति किम् तस्य भगिनी गृहे अभ्यासं करोति स श्रद्धया शृणोति अत गाययति अहं सङ्गीतं बहु इच्छामि कक्षां गच्छतु इत्युक्ते मम पुत्री न शृणोति एव किन्तु चलच्चित्रगीतानि सदा शृणोति मम गृहे समीप सर्वेपि सङ्गीतप्रियाः अतः सर्वदा भक्तिगीतानि भावगीतानि भजनानि सर्वाणि अपि शृणुमः मम गृहे अहम् एका एवं गीतं शृणोमि अन्य सर्वे वार्ता शृण्वन्ति चलच्चित्रगीतानि शृण्वन्ति तावदेव गृहे अस्माकं वचनानि केऽपि न शृण्वन्ति ते यथा इच्छन्ति तथा कुर्वन्ति किन्तु मम पार्श्वगृहे माता यद् वदति तत् सर्वेपि शृण्वन्ति पालयन्ति च किम् अन्यतः पति
अपि सा तथा वदति तथा शृणोति जानति वा? केषुचित् गृहेषु मातुः वचनगृहसदस्याः शृण्वन्ति, केषुचित् अन्य यतः वदन्ति तत् माता शृणोति, तावदेव। अस्तु, धन्यवादः। धन्यवादः। धन्यवाद। अतः अपि बहु सम्यक् आसीत्। अग्रतः गच्छन्तु। अधुना श्रीमती रूपाली सपकाल महोदया मनोगतं वदिष्यन्ति। रूपाली सपकाल महोदया। आम् आम्, सर्वेभ्यः नमो नमः। ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वरा, गुरु साक्षात् परब्रह्म, तस्मै श्री गुरुवे नमः। संस्कृत संभाषण वर्गस्य छात्राणां कृते नमो नमः। मम नाम रूपाली सुधीर सपकाल। अहं कोल्हापुर जनपदे इचलकरंजी नगरायां वसामि। बाल्यात् एव मह्यं संस्कृतं रोचते। ऑनलाइन मार्गेण एतत् शिबिरं भवति एतत् अहं न चिन्तयामि, किन्तु अत्र शिबिरे दिलीप देशपांडे महोदयाना तथा च रेणुका महोदयाना बहु अमूल्य मार्गदर्शनं प्राप्तम्। तैः कथितं भवन्तः सर्वैः उत्तम प्रकारेण सम्भाषणं कर्तुं शक्नुवन्ति। एतत् शिबिरेण मम आत्मविश्वासः वर्धितः। वर्गे बालकाः, युवकाः, वृद्धाः अपि सन्ति। राज्ये तथा विदेशे ये जनाः सन्ति, तेषां परिचयम् अपि जातम्। लक्ष्मण महोदयस्य भाषणेन अहं प्रेरिता। एतद् वर्ग अहं कदापि न विस्मरामि, सदैव स्मरामि, सदैव स्मरामि। धन्यवादः। धन्यवाद। अधुना श्री मुकेश महोदय एकं कथां कथिष्यति। मुकेश महोदय। अस्ति वा मुकेश महोदय? नास्ति चेत् अग्रे गच्छतु समीर महोदय। अधुना अन्तिमं मनोगतं जयश्री महोदया वदति। जयश्री महोदया अस्ति वा? आम् अस्ति अस्ति। मी माझा व्हिडिओ ऑन नाही करू शकते, सॉरी। मनोगत व्यक्त करते माझं। नमो नमः। अहं जयश्री, अहं पुण्यपत्तने निवासामि। अहम् आहारतज्ञा तथा च योगशिक्षिका अस्मि। संस्कृतभाषा पठितुम् इच्छामि, अतः अस्मिन् वर्ग आगतवती। शिक्षकद्वय सम्यक् पठितवान्। शिक्षकद्वय दृष्ट्वा अहं संस्कृतं प्रति प्रेरिता अस्मि। नियमितरूपेण संस्कृताभ्यासः करिष्यामि। संस्कृतभारती संस्थायाः कृते शतशः आभारः। धन्यवादः। धन्यवाद। धन्यवाद जयश्री महोदय। अधुना अग्रे गच्छामः। बीना महोदया एकं गीतं गायिष्यति। बीना महोदय। आम् आम्। नमो नमः। मम नाम बीना। व्हिडिओ सॉरी, व्हिडिओ मी हे करू शकत नाही। को होस्ट हॅज स्टॉप्ड माय व्हिडिओ। एक निमिष।
चिन्ता मास्तु, कृपया अस्तु। ओके। मम नाम बीना, बीना चल्मल। अहं पुण्यनगरे वसामि। अहम् अद्य सन्मुखे एकं गीतं प्रस्तुत करिष्यामि। सा एकं निमिषे। सा रे ग म ग रे सा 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 रे ग म ग रे सा सा रे नी रे ग म ग रे सा म ग रे सा सा म ग रे सा सा। शूरा वयं धीरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। दृढमानसा गतलालसा प्रियसाहसा सततं जनसेवका अतिभावुका शुभचिन्तका नियतं। धनकामना सुखवासना न च वञ्चना हृदये ऊर्जस्वला वर्चस्वला अतिनिश्चला विजये। गतभीतयो धृतनीतयो दृढशक्तयो निखिला यामो वयं समराङ्गणं विजयार्थिनो बाला। जगदीश हे परमेश हे सकलेश हे भगवन् जय मंगलम परमोज्ज्वलं नो देहि परमात्मनं नो देहि परमात्मनं नो देहि परमात्मनं। धन्यवादः। अत्यंत अतिसुन्दरं गीतं। धन्यवाद। अधुना श्री दिलीप पाटणकर महोदय एकां कथां कथिष्यति। दिलीप पाटणकर महोदय। दिलीप महोदय। दिलीप पाटणकर महोदय अस्ति वा त्वं? महोदय अग्रे गच्छतु। प्रायशः तत्र किमपि क्लेशः अस्ति। अग्रे गच्छामः। अधुना अपर्णा महोदय एकं शिशुगीतं सादरं करिष्यति। अपर्णा महोदय अस्ति वा? अपर्णा महोदय अनम्यूट भवतु। नमो नमः। मम नाम अपर्णा। अहम् एतत् गीतं मम दौहित्रीम् अहम् अभिनये शृणुयामि। तस्याः आयुः सार्ध 1 वर्षम् अस्ति। गीतं श्रुत्वा सा बहु मोदति। केशः शिरः कर्णौ च भालं नेत्रे गल्लौ च। केशः शिरः कर्णौ च भालं नेत्रे गल्लौ च।
नासिका मुखं दन्तः ओष्ठौ जिह्वा चिबुकं ग्रीवा स्कन्धौ जिह्वा चिबुकं ग्रीवा स्कन्धौ वक्षस्थलं च उदरं नाभिः कटिः पृष्ठं तथैव श्रोणि कटिः पृष्ठं तथैव श्रोणि ऊर्परौ मणिबन्धौ हस्तौ ऊरु जानुनी तथैव पादौ ऊरु जानुनी तथैव पादौ शरीरमेकं देवमन्दिरम् शरीरमेकं देवमन्दिरं स्वस्थं भवतु निरन्तरं स्वस्थं भवतु निरन्तरं स्वस्थं भवतु निरन्तरं धन्यवाद धन्यवाद अपर्णा महोदय। अधुना वयं प्रतिभा प्रदर्शनस्य अन्ततः आगच्छतः। अन्ततः सुलभा महोदय गीतं सादरं करिष्यति। सुलभा महोदय। सुलभा महोदय। हाँ आम् नमो नमः। अहं जन्मदिन शुभाशय गीतं गायामि। इदम् अतिसुन्दरम् अर्थपूर्णं गीतं चिन्मय मिशनस्य तेजोमयानन्द स्वामी महोदयेन रचितम्। एकं निमिषम्। जन्मदिनमिदं अयि प्रिय सखी जन्मदिनमिदम् अयि प्रिय सखी शन्तनोतु ते सर्वदा शन्तनोतु ते सर्वदा प्रार्थयामहे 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 भवशतायुषी प्रार्थयामहे भवशतायुषी ईश्वरं सदा त्वां च रक्षतु ईश्वरं सदा त्वां च रक्षतु पुण्यकर्मणा कीर्तिमर्जय पुण्यकर्मणा कीर्तिमर्जय जीवनं तव भवतु सार्थकम् जीवनं तव भवतु सार्थकम् भवतु सार्थकम् भवतु सार्थकम्। धन्यवादः। महोदय अनम्यूट भवतु। समीर महोदय। मधुरं गीतयाः प्रतिभा प्रदर्शनं सम्पूर्णम् आसत्। अतः अस्य श्रेयम् अस्माकं शिक्षकाणामेव। अतः वर्गशिक्षकौ मनोगतं वदतु इति प्रार्थना करोमि। रेणुका महोदय अनम्यूट भवतु। रेणुका महोदय। नमो नमः। अद्य अस्माकं संस्कृत सम्भाषणशिबिरस्य समापनं समारोहः अस्ति। तर्हि शिक्षिकारूपेण एषः उत्तम अनुभवः। छात्रान् पाठयितुं बहु आनन्दम् अनुभवामि। मम एका इच्छा अस्ति, वयं कुत्रापि गच्छामः चेत् संस्कृतभाषायां मध्ये एव वदामः।
तथा च स्वस्य कुटुम्बानां संस्कृतसम्भाषणं पाठ्य च। एषा एव मम एका इच्छा अस्ति। मम सादृशः भवतः अपि संस्कृतशिबिराणि चालयन्तु इति मम निवेदनं। कृपया संस्कृत नियमितरूपेण पठयन्तु इति तेषां प्रगतेः अनेकाः। जयतु संस्कृतं, जयतु भारतं। शुभाशयः। धन्यवादः। उपस्थिताः महाभागाः श्रीमान् शिरीष भेडसगांवकर महाभागान् तथा च लब्धमानः अतिथिमहोदयः श्रीमान् राजेश पत्कर महोदयं तथा च ज्येष्ठान् छात्रान् अन्यान् अपि छात्रान् सर्वान् अहं प्रथमतः नमस्करोमि। प्रथमतः सर्वेः सफलतायै संस्कृत संभाषण वर्गं पूर्णं कृतवन्तः। अतः सर्वान् अहं अभिनन्दनानि करोमि। अद्यतन समारोपस्य दिने मम मनसि भावद्वयं वर्तते, नाम आनन्दमपि अस्ति, दुःखमपि अस्ति। दुःखं यतोहि यत् संभाषण वर्गस्य अन्तिमं दिनमस्ति, अनन्तरम् एतादृशं छात्रगणं पुनः प्रायशः न लभ्यते, अतः किञ्चित् दुःखमपि मनसि भवति। आनन्दं भवति यतोहि सर्वे छात्राः संस्कृत संभाषणं सम्यक् कृतवन्तः, वर्गं कृतवन्तः। अधुना संस्कृत संभाषण मार्गे सर्वे सिद्धाः भवन्ति, अग्रे गच्छन्ति इति मम विश्वासः अस्ति। सर्वे छात्राः उत्तमाः छात्राः, सर्वे नियमितरूपेण कक्षायाम् आगतवन्तः। अधुना छात्राणाम् उत्साहः तदनन्तरं जिज्ञासा महन्तं सन्तोषम् अहम् अनुभवामि। संस्कृत भारती नैकाः उपक्रमाः चालयति इति वयं सर्वे जानीमः। तान् सर्वान् उपक्रमान् उपयुज्य, तान् सर्वान् उपक्रमान् भवन्तः सर्वे स्वप्रगतिं संसाध्य अग्रे संस्कृत संभाषणं सम्यक् करिष्यन्ति इति मनसि विश्वासः अस्ति। तर्हि नियमितरूपेण अभ्यासं कुर्वन्तु सर्वे। सर्वे उपक्रमाणां लाभं स्वीकृत्य अग्रे गच्छतु। भवन्तः उत्साहः एतादृशमेव वर्धमाना भवेयुः इति अहं प्रार्थये। सर्वेभ्यः छात्रेभ्यः पुनः एकवारं शुभाशयाः तथा च धन्यवादान् विहरामि। मम वचनात् विरमामि। धन्यवादः। महोदय धन्यवादः। अधुना वयं मुख्य मार्गदर्शने आगच्छामः। अद्यतनकार्यक्रमे अस्माकं भाग्येन संस्कृतभारती पक्षतः मुख्यवक्ता श्रीमान् शिरीष भेडसगांवकर महोदयः अस्ति। श्री वीरेन्द्र स्वामी महोदयः अधुना शिरीष महोदयस्य परिचयं करिष्यति। श्री वीरेन्द्र स्वामी महोदयः। नमो नमः। शिरीष राय भेडसगांवकर मूलतः कोल्हापुरतः अस्ति। गत ४४ वर्षेभ्यः राष्ट्रीय स्वयंसेवक संघस्य पूर्णकालिक प्रचारक अस्ति। गत 10 वर्षेभ्यः संस्कृत भाषा महाराष्ट्र, गुजरात, गोवा प्रान्तानां क्षेत्र संगठन मंत्री रूपेण कार्य कृतवान्। अधुना अखिल भारतीय प्रचार प्रमुख रूपेण कार्यरता अस्ति। नमो धन्यवाद। धन्यवाद महोदय। अधुना मुख्यवक्ता श्री शिरीष भेडसगांवकर महोदयः मार्गदर्शनं करोतु इति प्रार्थना। महोदय। नमस्कारः। अस्माकं शिबिरस्य अस्य सम्भाषणवर्गस्य प्रमुख अतिथिमहोदयः तथैव शिक्षकद्वयं, भगिन्यः, बान्धवाश्च
अहं प्रथमं भवतां सर्वेषाम् अभिनन्दनं करोमि, यतोहि भवन्तः संस्कृतं पठन्ति। संस्कृतस्य महत्त्वं भवन्तः सर्वे जानन्ति, अतः तद्विषये अहम् अधिकं न वदामि। परन्तु गत 10 दिनाभ्यन्तरे अस्मिन् सम्भाषणवर्गे भवतां सर्वेषाम् एकः भ्रमः निश्चयेन दूरं गतः स्यात् इति मन्ये, यत् संस्कृतं कठिनमस्ति। बहुनां जनानाम् एषा धारणा अस्ति यत् संस्कृतं कठिनम्, परन्तु अत्र 10 दिनाभ्यन्तरे वयं दृष्टवन्तः संस्कृतम् अतीव सरलम्। संस्कृतेन वयं सहजतया वार्तालापं कर्तुं शक्नुमः इति अनुभवं वयं प्राप्तवन्तः। संस्कृतं भाषा अस्ति, यथा मराठी भाषा अस्ति, हिंदी भाषा अस्ति, आंग्ल भाषा अस्ति, संस्कृतमपि तथैव भाषा अस्ति। भाषा इत्युक्ते यया वयं भाषणं कुर्मः सा भाषा। अतः संस्कृतेन अपि सामान्यं सम्भाषणं कर्तुं शक्यते वा इति कदाचित् जनानां मनसि प्रश्नः भवति। परन्तु संस्कृतं केवलं पूजापाठस्य मन्त्राणां स्तोत्राणां भाषा इति न। संस्कृतं ग्रन्थानां भाषा, विदुषां भाषा इति अपि न। तत्तु अस्ति एव, परन्तु संस्कृतं सर्वेषां भाषा। वयं सामान्य वार्तालापमपि संस्कृतेन कर्तुं शक्नुमः। एतादृशम् अनुभवं वयम् अत्र प्राप्तवन्तः। वयं कथं पठितवन्तः? यथा वयं मातृभाषा गृहे मातृभाषां पठितवन्तः, अथवा अस्माकं गृहे शिशुः मातृभाषां पठति, तया पद्धत्या वयं पठितवन्तः। शिशुः मातृभाषां कथं पठति? माता वदति, शिशुः शृणोति। पिता वदति, शिशुः शृणोति। पितामही वदति, पितामहः वदति, भ्राता वदति, भगिनी वदति, सर्वे वदन्ति। एकमेव वाक्यं शिशुः पुनः पुनः शृणोति, सः अपि वदति। अतः सः शृणोति, पुनः पुनः शृणोति, तेन सः वक्तुं शक्नोति। अत्र अस्माकं सम्भाषणवर्गे अपि शिक्षकः पूर्णतः संस्कृतेन एव उक्तवान्। शिक्षकद्वयमपि पूर्णतः संस्कृतेन एव उक्तम्। तयोः भाषणं श्रुत्वा, तयोः वचनानि श्रुत्वा वयं उक्तवन्तः। श्रवणम् इति भाषापठने प्रथमं सोपानम्। भाषापठनस्य शास्त्रीय पद्धति एषा एव अस्ति। अनया पद्धत्या यदि वयं भाषां पठामः, प्रथमं श्रवणम्, अनन्तरं भाषणम्, अनन्तरं पठनम्, अनन्तरं लेखनम्, अनन्तरं व्याकरणम्। गृहे शिशुं माता एवं न पाठयति, एतत् एकवचनमस्ति, एतत् बहुवचनमस्ति, एतत् स्त्रीलिङ्गम् अस्ति, एतत् पुल्लिङ्गम् अस्ति, एवं न पाठयति। परन्तु शिशुः पठति, वयमपि पठितवन्तः। अनया पद्धत्या यदि वयं भाषां पठामः, वयं भाषां सम्यक् शीघ्रं पठितुं शक्नुमः। वस्तुतः भाषा पठने व्याकरणस्य स्थानं बहु अनन्तरम् अस्ति। प्रथमं सोपानं श्रवणं, भाषणं, पठनं, लेखनम्, अनन्तरं व्याकरणम्। वयमपि मातृभाषया वदामः, तदा प्रत्येकं शब्दस्य व्याकरणं न जानीमः।
तथापि वयं वक्तुं शक्नुमः, वयं यद् वदामः अन्ये अवगच्छन्ति, अन्ये वदन्ति वयमपि अवगच्छामः। यद्यपि वयं व्याकरणं न जानीमः तथापि मातृभाषया वयं सम्यक् व्यवहारं कर्तुं शक्नुमः। तथैव संस्कृतभाषा अपि अस्ति। संस्कृतभाषया वयं सहजतया सम्भाषणं कर्तुं शक्नुमः। भाषा तदा एव जीवन्ती भवति यदा सा सर्वेषां मुखेषु भवति। केवलं ग्रन्थे भाषा अस्ति, सा भाषा इति कथम्? अतः वयं संस्कृतं सर्वेषां मुखेषु आनयामः। संस्कृतभारती एतादृशानि सम्भाषणशिबिराणि चालयति। सम्पूर्णदेशे विश्वे अपि वयम् एतादृशानि शिबिराणि चालयामः। गत 40 वर्षेभ्यः सामान्यतः 1,40,000 सम्भाषणशिबिराणि वयं चालितवन्तः। दिल्लीमध्ये खासदार जनानां कृते अपि चालितवान्। तथैव ये गिरिवासी जनाः सन्ति, वनवासी जनाः सन्ति, तेषां कृते अपि वयं शिबिराणि चालयामः। अस्माकम् अनुभवः अस्ति, यः कोऽपि संस्कृतेन वक्तुं शक्नोति, यः अज्ञः अस्ति, यः लेखितुं न शक्नोति, पठितुं न शक्नोति, सः अपि संस्कृतेन भाषितुं शक्नोति। संस्कृतं सर्वेषां भाषा, संस्कृतं सर्वेषां, संस्कृतं सर्वत्र इति भूमिकां स्वीकृत्य वयं संस्कृतं सर्वत्र प्रसारयामः। प्रति ग्रामं, प्रति गृहं, प्रति जनं प्रति वयं संस्कृतं नयामः। सर्वेषां मुखेषु संस्कृतम् आनयामः। तदर्थम् एतादृशानि सम्भाषणशिबिराणि वयं चालयामः। कदाचित् अस्माकं भारतराष्ट्रम् एतादृशम् आसीत्, यत् भारते सर्वत्र संस्कृतम् आसीत्। अस्माकं शिक्षणस्य भाषा संस्कृतमेव आसीत्। नालन्दा तक्षशिलादि विद्यापीठानां वर्णनानि वयं शृण्मः। नालन्दा विद्यापीठे 200 विषयाः पाठ्यन्ते स्म। संपूर्ण विश्वतः युवकाः अत्र उच्च शिक्षणार्थम् आगच्छन्ति स्म। अधुना अस्माकं युवकाः अन्यदेशं गच्छन्ति उच्चशिक्षणार्थं। परन्तु आसीत् सः कालः, तदा विश्वतः उच्चशिक्षणार्थं युवकाः भारतम् आगच्छन्ति। सर्वे विषयाः अत्र संस्कृतेन एव पाठ्यन्ते स्म। अस्माकं शिक्षणस्य भाषा संस्कृतमासीत्। मनोरञ्जनस्य भाषा अपि संस्कृतमासीत्। नाटकानि तदर्थमेव संस्कृतेन लिखितानि खलु। जनाः नाटकानि पश्यन्ति स्म। संस्कृतनाटकानि सर्वे अवगच्छन्ति स्म। अतः मनोरञ्जनस्य भाषा अपि संस्कृतमासीत्। राज्यव्यवहारस्य भाषा अपि संस्कृतमासीत्। कौटिल्यस्य अर्थशास्त्रं संस्कृतेनैव आसीत्। अतः संस्कृतम् अस्माकं देशे सर्वत्र। भारतं तदा विश्वे सर्वश्रेष्ठं राष्ट्रम् आसीत्। विश्वस्य गुरुपदे आसीत्। सुवर्णशालिनं राष्ट्रम् आसीत्। सुवर्ण वैभवशालिनं राष्ट्रम् आसीत्। एतादृशं राष्ट्रम् अस्माकं पूर्वजाः कृतवन्तः संस्कृते यत् ज्ञानं विज्ञानम् अस्ति तेन आधारेण। अतः संस्कृतं ज्ञानभाषा अपि अस्ति। हाँ, संस्कृते अध्यात्मं तत्त्वज्ञानम् अस्ति इति वयं सर्वे जानीमः। संस्कृते साहित्यम् अस्ति इत्यपि जानीमः। कालिदासः, तस्य नाटकानि, काव्यानि इत्यादि सन्ति एव। परन्तु संस्कृते विज्ञानमपि अस्ति। भास्कराचार्यस्य गणितं, चरकसुश्रुतयोः आयुर्वेदः, आर्यभट्टवराहमिहिरयोः खगोलविज्ञानं, पराशरमुनेः कृषिशास्त्रं, नागार्जुनस्य रसायनशास्त्रं, कणादस्य वैशेषिकदर्शनम् इत्युक्ते भौतिकशास्त्रं, फिजिक्स्, भरद्वाजमुनेः तन्त्रज्ञानविज्ञानम्। एवं विज्ञानस्य सहस्रशः लक्षशः ग्रन्थाः सन्ति। कौटिल्यस्य अर्थशास्त्रं, भरतमुनेः नाट्यशास्त्रं, शारङ्गधरस्य सङ्गीतशास्त्रं, जकणाचार्यस्य शिल्पशास्त्रम्। एतादृशं कलाविषयकाः ग्रन्थाः, राज्यशास्त्रविषयकग्रन्थाः, अर्थशास्त्रविषयकाः ग्रन्थाः, पर्यावरणविषयकाः ग्रन्थाः सहस्रशः लक्षशः।
अतः एव विश्वे जनाः संस्कृतं पठन्ति। भारतात् बहिः 1200 विश्वविद्यालयेषु संस्कृतस्य अध्ययनम् अध्यापनं भवति। विश्वे जनाः किमर्थं संस्कृतं पठन्ति? कारणं संस्कृतं ज्ञानभाषा अस्ति। अनेन ज्ञानेन अस्माकं पूर्वजाः भारतं वैभवशालिनं राष्ट्रं कृतवन्तः। वयं संस्कृतं पठामः, संस्कृते यत् निहितं ज्ञानमस्ति तदपि स्वीकुर्मः। अधुना विश्वे अपि यत् ज्ञानमस्ति कयापि भाषया भवतु तदपि स्वीकुर्मः। अनन्तरं द्वयोः संयोजनेन अस्माकं भारते याः समस्याः सन्ति तासां निवारणं कृत्वा भारतं पुनः वैभवशालिनं कुर्मः। भारतं पुनः विश्वे सर्वश्रेष्ठं करिष्यामः। वस्तुतः तदर्थम् एव वयं संस्कृतं पठामः। वयं संस्कृतस्य अध्ययनेन अस्माकं ज्ञानभण्डारं प्राप्स्यामः। ज्ञानभण्डारं न केचन वदन्ति ज्ञानसागरः। अस्माकं पुरतः एषः ज्ञानसागरः उद्घाटितः भवति। यं कमपि विषयं वयम् इच्छामः तं विषयं वयं पठितुं शक्नुमः। तद् ज्ञानं वयं स्वीकुर्मः। तेन ज्ञानेन पुनः भारतं सर्वश्रेष्ठं करिष्यामः। अधुनापि यद् ज्ञानं वर्तते तदपि स्वीकुर्मः। एतादृशं महत् लक्ष्यं स्वीकृत्य संस्कृतभारती कार्यं कुर्वन्ति। संस्कृतभारती सेवाभावी संस्था वर्तते। संस्कृतभारत्यां ये कार्यकर्तारः कार्यं कुर्वन्ति, अस्माकं शिक्षकाः अस्मान् पाठितवन्तः, तेभ्यः वयं किमपि वेतनं न ददामः, मानधनं अपि न ददामः। ते सेवारूपेण कार्यं कुर्वन्ति। संस्कृतभारत्यां सर्वे सेवारूपेण कार्यं कुर्वन्ति। सर्वे संस्कृतप्रेमिणः एकत्र आगत्य संस्कृतस्य संवर्धनार्थं कार्यं कुर्वन्ति। तदेव संस्कृतभारती। वयं सर्वे मिलित्वा एव संस्कृतभारती। भवन्तः सर्वे संस्कृतप्रेमिणः, अतः एव सम्भाषणवर्गम् आगतवन्तः। अतः भवन्तः अपि संस्कृतप्रेमिणः, भवन्तः अपि संस्कृतभारती एव। अतः वयं सर्वे मिलित्वा पुनः संस्कृतस्य संवर्धनं कुर्मः। एतां ज्ञानभाषां संवर्धयामः। भारते सर्वत्र संस्कृतं नयामः। भारतम् एकात्म राष्ट्रं करिष्यामः, सुसंगठितं राष्ट्रं करिष्यामः, संस्कृतेन संस्कृतमयं राष्ट्रं करिष्यामः। एतादृशः संकल्पः, एतादृशः स्वप्नः अस्माकं सर्वेषाम् अस्ति। तत् सर्वं स्वप्नं साकारीकर्तुं संस्कृतम् एकं साधनं। संस्कृतस्य आधारेण वयं सर्वान् एकत्र आनयामः। सर्वे संस्कृतजनाः, सर्वे समानाः। वयं सर्वे मिलित्वा वयं संस्कृतं पठामः, अन्यान् अपि पाठयामः। एवं प्रकारेण वयं सर्वत्र संस्कृतं नयामः। तदर्थं सर्वेभ्यः अहं शुभाशयान् ददामि। एषः सम्भाषणवर्गः इत्युक्ते संस्कृत अध्ययनस्य अद्य समापनं नास्ति, संस्कृत शिक्षणस्य आरम्भः। वयं संस्कृतं पठामः। तदर्थं भिन्न भिन्न उपायाः, भिन्न भिन्न उपक्रमाः संस्कृतभारती द्वारा चाल्यन्ते। तद्विषये भवतां ये शिक्षकाः सन्ति ते शिक्षकाः भवतां वक्तवन्तः स्युः। अस्माकं सङ्केतस्थलमस्ति संस्कृतभारती.in www.संस्कृतभारती.in। तत्र गत्वापि भवन्तः एतत् सर्वं द्रष्टुं शक्नुवन्ति। अतः तेन आधारेण अथवा येन केनापि प्रकारेण वयं सम्यक् संस्कृतं पठामः। अहं पठामि, अन्यान् अपि पाठयामि। एवं प्रकारेण वयमपि सर्वान् पाठयामः, सर्वत्र संस्कृतं नयामः। एकेन दीपेन अन्यः दीपः ज्वालनीयः, सर्वत्र प्रकाशः करणीयः। तदर्थं तद्वत् वयं सर्वे अहं पठामि, अन्यान् अपि पाठयामि। एवं प्रकारेण वयं सर्वत्र भारतं संस्कृतमयं राष्ट्रं करिष्यामः। तदर्थं सर्वेभ्यः शुभाशयान् ददामि। सर्वेभ्यः साहाय्यं कर्तुं तु वयं सर्वे स्मः एव। अतः सर्वेभ्यः शुभाशयान् दत्वा अहं विरमामि। नमस्कारः।
धन्यवाद महोदय। अधुना अतिथि महोदय श्री राजेशस्य परिचय श्री योगेश महोदय करिष्यति। योगेश महोदय। महोदय नमो नमः। श्रीमान राजेश पुसत्कर महोदय नाशिक नगरे निवसति। एचजीजीएस अभियांत्रिकी महाविद्यालयतः निर्माणम् अभियन्ता इति लौकिकशिक्षणं प्राप्तं महोदयेन। महिन्द्रा एंड महिन्द्रा तथा गैब्रिएल इंडिया इति नामाङ्किताय संस्थायां कार्यं कृत्वा स्वस्य यन्त्रागारं स्थापितवान्। महोदयस्य यन्त्रागारे जलबन्धस्य द्वाराणि निर्माणं क्रियन्ते। रोटरी क्लब ऑफ नाशिक रिवर्ड साइड इति संस्थाया अध्यक्षपदम् अपि भूषितं महोदयेन। अहं महोदयं प्रार्थये यत् कृपया अस्मान् बोधयतु इति। नमो नमः महोदय। श्री राजेश पुसत्कर महोदय मार्गदर्शनं करोतु इति विनन्तिमस्ति। श्री राजेश महोदय अस्ति वा महोदय? राजेश महोदय न महोदय अस्ति वा? दृश्यन्ते न दृश्यन्ते। आसीत्। अत्र तु न दृश्यन्ते। कुत्र गतवान्? संदीप महोदय दूरवाणीं करोतु न हाँ एकवारं। आमां करोमि, प्रयत्नं करोमि। हा निमिषद्वयात् आगमिष्यति। महोदय दूरवाणीं न उन्नयति। मौर्य महोदय महोदय अग्रे गच्छामः वा? सः दूरवाणीं न उन्नयति। अग्रे गच्छामः।